ॐ गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः अग्निया गर्भं दधिरे विरूपास्तान आपः शग्गस्यो न भवन्तो यासागुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानाम् मधुश्च्युतः शुचयो याः पावकास्तान आपः शग्गस्यो न भवन्तो यासान् देवादिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपः शग्गस्यो न भवन्तो शिवेन मा चक्षुषा पश्यतापः शिवया तनुवोपस्पृशतत्वचं मे सर्वागुम् अग्निगुं रप्सुषतो हुवे वो मयि वर्चो बलमोजो निधत्ता पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि माम् शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतुगुं रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्स्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातो वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीताम् बृहद्भिः सवितस्त्रिभिः वरुषिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानिरध्येति ऋषिभिः संहृतगुं रसम् सर्वगुं सपूतमश्नाति स्वदितं मातरिश्वना पावमानेर्यो अध्येति ऋषिभिः संहृतगुं रसम् तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधूदकम् पावमाने स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगुं हितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्धयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संहृतो रसः
ब्राह्मणेष्वमृतं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोऽध्यामगं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातो सोमः स्वस्त्या वरुणः समीच्य यमो राजा प्रवृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातो भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः।